सिन्दुराननम् अंगं हरे पुलकभूषणमाश्रयन्ति भृङ्गाङ्गनेव मुकुलाभरणं कमालम् अंगीकृता किल विभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवताया मुग्धा मुहुर्विदगली वदने मुरारे प्रेमत्रपाग्रणिहितानि गतागतानि मालादृशोर्मधुरीव महोत्पलेया सा मे श्रियं जातु सागर संभवाय विश्वामरेन्द्र पदविभ्रमदानदक्ष आनन्दरेतुरलितं मुरलिशोभि ईशान्यशीलमैक्षणवीक्षणार्थम् इन्द्रीवरोदर सहोदरमिन्दिराय आमीलिताक्षमधिगम्य मुदा मुकुन्द आनन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकलस्त्रिकलीनिकपद्मनेत्रम् भूत्ये भवेन भुजनशयनाय कालाम्बुदारि ललितोरसिकैकभारे नाराधरे स्वरिया प्रजनगणेव समस्त जगतां महनीय मूर्ति स्वद्राणि मे दिशतु भार्गवनन्दनाय भाग्यान्तरे मुरलितसंगतुमेय आरावळीव हरिणीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयाय प्राप्तं पदं प्रथमतः खलु यत्र भावात् माङ्गल्यपाति मधुमन्दिरमन्मरेण मय्यापते दलिनमन्दरमीशनाथं मन्दारसंचमकरालय कन्यकाय कल्याणयानुपवनो द्रविणाम्बुदार अस्मिन् किञ्चन विषङ्गे दुष्कर्म कर्म ममनीय चिराय दूरं नारायण प्रणयलीलनाहुवाः इष्टा विशिष्टमतयोऽपि सुलभं भजन्ते पुष्टिं प्रहृष्टकमलोदरदीप्तरिष्टां पुष्टिं प्रशस्तममुष्टकरभिष्टराय ये देवनेति गरुडध्वजसुन्दरेति शाकाम्बरेति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकल्पितसमन्वयायै तस्यै नमो त्रिभुवनैककुलोत्सरण्ये सृष्टे नमोऽस्तु शुभकर्मफलप्रसूते रत्ये नमोऽस्तु रमणीय गुणार्णवायै सत्ये नमोऽस्तु शतभद्रनिकेतनायै पुष्टे नमोऽस्तु पुरुषोत्तम वल्लभायै नमोऽस्तु नालीक निवाननायै नमोऽस्तु दुग्धोदधिजन्मभूम्यै नमोऽस्तु सोमामृत सोदरायै नमोऽस्तु नारायण वल्लभायै नमोऽस्तु हेमाम्बुज पीठिकायै नमोऽस्तु भूमण्डल नायकायै नमोऽस्तु देवादिदयापरायै नमोऽस्तु शारदाइन्द्रवल्लभायै नमोऽस्तु देव्यै भृगुनन्दनायै नमोऽस्तु विष्णोरुचिस्तिकायै नमोऽस्तु लक्ष्मी कमलालयायै नमोऽस्तु दामोदर वल्लभायै नमोऽस्तु काम्ये कमलेक्षणायै नमोऽस्तु पूज्ये भुवनप्रसूते नमोऽस्तु देवादिभिरर्चितायै नमोऽस्तु नन्दात्मज वल्लभायै सम्पत्कराणि सकलेन्द्रिय नन्दनानि साम्राज्यदान निरतानि सरोरुहाक्षि तद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातर निशं कलयन्तु मान्ये यत्कटाक्ष समुपासनाविधिः सेवकस्य सकलार्थ सम्पदः सन्तनोति वचनाङ्गमानसै स्वां मुरारिहृदयेश्वरीं भजे सरसिजनयने सरोजहस्ते धवलतरांकुशगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरे प्रसीद मह्यं चित्तस्थितिलकरकुम्भमुखावशिष्टं सर्वाङ्गिनी विमलचारुजलप्रदायि प्रातर्नमामि जगतां जननीमशेषा लोकादिनाथ गृहिणी ममतादिपुत्री कमले कमलाक्ष वल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गै अवलोकय माम किञ्चनादं प्रथमं पात्रमकृत्रिमं दयाय बिल्वाटवी मध्यरसस्सरोजे सहस्रपत्रे सुखसन्निविष्टाम् अष्टापदाम्बोधराणि पद्मम्
सुवर्णवर्णां प्रणमामि लक्ष्मी कमलासनानिलालये लिखितामक्षरमहिमस्य जन्तो परिमार्जयमातरज्ञाते दलितद्वारनिवासदुःखदोषिणीम् अम्बोरुहं जन्मगृहं भवत्य वक्षस्थलं बद्धगृहं मुरारे कारुण्यदयल्पय पद्मवासे लीलागृहं मे हृदयारविन्दम् सुवन्तिये सुजविरमतिविरमम् त्रयीमयीं त्रिगुणनादरं रमां गुणादिका गुरुतर वाक्यवादिता भवन्ति ते बुधपदपाशयाः कनकदारास्तवप्रि शङ्कराचार्य निर्मितं त्रिसन्ध्यं पठे नित्यं सकुबेर समो भवेत् नारायणं परब्रह्मं सर्वकारणकारकं प्रपद्ये वेङ्कटेशायं तदेव श्रीकल्पवल्ली अम्मा भवानी कैलासराणी कन्याकुमारी कैलासराणी कन्याकुमारी कलकत्ता काली श्रीकल्पवल्ली कलकत्ता काली श्रीकल्पवल्ली मासिमुनि अद्दानिवम्मा मासिमुनि अद्दानिवम्मा सिरिसिरुवगा వచ్చావమ్మా అమ్మా భవానీ దుర్గా భవానీ నిన్ను శరణంటిమి మమ్ము కరుణించు శ్రీకల్పవల్లి కరుణించు శ్రీకల్పవల్లి అమ్మా భవానీ జగదేక మాతని అతిలోక సుందరి జగదేక మాతని అతిలోక సుందరి జగములు సిరినగములుగా చేసి జగములు సిరినగములుగా చేసి జయములియగా వచ్చావమ్మా మాసిముని అద్దానివమ్మా మాసిముని అద్దానివమ్మా సిరిసిరులివ్వగా వచ్చావమ్మా అమ్మా భవానీ దుర్గా భవానీ నిన్ను శరణంటిమి మమ్ము కరుణించు శ్రీకల్పవల్లి కరుణించు శ్రీకల్పవల్లి అమ్మా భవానీ శ్రీ లలితా పరమేశ్వరి. ఈ వీడియోని లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి ప్లీజ్.